हरिः ओम् नमस्काराः। गतवर्गे वयं त्वा तुमुन् इति रूपाणि पठितवन्तः। कुत्र त्वा इति प्रयोगः भवति? यत्र वयं कार्यद्वयं कुर्मः, क्रियाद्वयं। प्रथमम् एका क्रिया, अनन्तरम् अपरा क्रिया। उदाहरणं, बालिका पाठशालां गच्छति, संस्कृतं पठति। प्रथमा क्रिया, प्रथमं किं करोति? पाठशालां गच्छति, अनन्तरं पठति। प्रथमं किं? गच्छति, अथवा त्वारूपं गत्वा। बालिका पाठशालां गत्वा पठति। अत्र अस्माकं आवलिः अस्ति किल, दट् सो काल्ड् L1 पैकेट्। सर्वेषां समीपे बहुवारं दर्शितम् एतत्। यदि अत्र यानि दत्तानि एतानि रूपाणि जानन्ति, स्मरन्ति चेत् किमपि अन्यद् न आवश्यकम्, सर्वमपि अत्रैव अस्ति। उदाहरणं पश्यन्तु, अत्र पिबति इति अस्ति। पिबति प्रथमं, अथवा पठति। लेट् अस् स्टार्ट् वित् पठति। पठति. So everybody has this, right? It was shared with you many times. Believe me, if you are familiar with this, अत्र एतस्मिन् यानि क्रियापदानि सन्ति, अत्र विशेषपदानि इत्यपि चिन्ता मास्तु। विशेषक्रियापदानि, डोंट वरी अबाउट विशेषक्रिया। अत्र यानि क्रियापदानि अत्र सन्ति, so what are given here, all the forms are here in one place. अत्र एतेषाम् अभ्यासं कुर्वन्ति चेत् तत् पर्याप्तम्। उदाहरणं पश्यन्तु, पठति। पठति आज्ञारूपं पठतु, आज्ञा प्रार्थना। भूतकालरूपं पठितवान्। पूर्वं गतवर्गे पठितवान्, बहुवचनं पठितवन्तः। गतवर्गे वयं त्वा इत्यस्य प्रयोगं पठितवन्तः, पठितवती, पठितवत्यः। भविष्यत् पठिष्यति। वयं आगामिनि वर्गे अव्ययानि पठिष्यामः। अव्ययानि, those which do not change, like api, right? Chet, tva, tumin api avyayani eva. So they are the same in all genders and all vachanas and all that. They are called avyayas. आगामिनि वर्गे वयम् अव्ययानां पाठं पठिष्यामः। भूतकाल, भविष्यत्काल, पठिष्यति। त्वा रूपं पठित्वा। पठति, पठित्वा। पठित्वा इत्युक्तौ कः अर्थः? पठनानन्तरं किमपि करोति, अतः पठित्वा। वयं त्वा पाठं पठित्वा अनन्तरं तुमुन् पाठं पठिष्यामः। तुमुन् पाठं पठित्वा अव्ययानां पाठं पठिष्यामः। त्वा, आफ्टर् दट् पठित्वा। तुमुन् पठितुं। बालिका पाठशालां गच्छति, संस्कृतं पठति। बालिका पाठशालां गत्वा संस्कृतं पठति। अत्र कार्यद्वयं। प्रथमं स्टेप् नंबर 1 सोपानं, प्रथमसोपानं किं? पाठशालां गच्छति, the girl goes to the school, number 1. Number 2, after going there, having gone there, किं करोति? संस्कृतं पठति. You must be wondering, पाठशालां गत्वा संस्कृतं पठति वा? आम्. Yeah, in school संस्कृतं is taught, can be taught. पाठशालां गच्छति, संस्कृतं पठति। बालिका पाठशालां गत्वा संस्कृतं पठति। स्पष्टं? Now you can use
तुमुन् प्रयोग बालिका पाठशालां किमर्थं गच्छति पाठशालां गच्छति किमर्थं वाट् फॉर संस्कृतं पठितुं how do you get tumun it is right there in the last column patati tumun rupam patitum so why does the girl go to school to study संस्कृतं पठितुम् अतः वाक्यं किं भवति बालिका संस्कृतं पठितुं पाठशालां गच्छति पाठशालां गत्वा बालिका किं करोति पाठशालां गत्वा बालिका संस्कृतं पठति अत्र आर्डर डजंट मैटर बालिका पाठशालां गत्वा संस्कृतं पठति पाठशालां गत्वा बालिका संस्कृतं पठति so the change of order of words doesn't change the meaning that's the beauty of sanskritam right but in english language like english even if you change position of one word here and there the whole sentence meaning changes so that's the beauty of sanskritam so evam patadatoh tumun tva let us take evam क्रीडति let us take क्रीडति द्वितीयं पदम् क्रीडति बालाः बालकाः क्रीडाङ्गणे क्रीडन्ति बालकाः किं कुर्वन्ति बालकाः क्रीडाङ्गणं गच्छन्ति क्रीडन्ति बालकाः क्रीडाङ्गणं मीन्स् यत्र क्रीडा भवति प्लेस् वेर् क्रीडा हेपन्स् वाट् एवर् सो बालकाः क्रीडाङ्गणं गच्छन्ति क्रीडन्ति बालकाः क्रीडाङ्गणं त्वारूपं किं भवति बालकाः क्रीडाङ्गणं गत्वा क्रीडन्ति बालकाः किमर्थं क्रीडाङ्गणं गच्छन्ति टु डू वाट् क्रीडति तुमुन् रूपं if you are not it is standard right patati patitum क्रीडति पठति पठितुं क्रीडति क्रीडितुं खादति खादितुम् एवं भवति भवितुं लिखति लिखितुं न लेखितुं लिखति लेखितुम् अत्र अस्ति so you don't have to go and search anywhere else it is there in our L1 packet that was distributed to you दृष्ट्वा बालकाः पाठशालां किमर्थं गच्छन्ति बालकाः क्रीडितुं पाठशालां गच्छन्ति और बालकाः क्रीडितुं क्रीडाङ्गणं गच्छन्ति boys go to the playground to play so एवम् अत्र पुस्तके अपि अभ्यासः अस्ति तद् भवन्तः कृतवन्तः किल त्वा तुमुन् तत्र एवं वाक्यद्वयम् अस्ति योजयित्वा त्वा उपयुज्य वाक्यानि तद् अभ्यासं भवन्तः कृतवन्तः त्वा तुमुन् इदानीं नूतनं पाठं पठामः परिवर्तनं भवतु परिवर्तनं इदानीम् अत्र अभ्यासः अस्ति अत्र त्वा उपयुज्य वाक्यानि सन्ति कपिलः ग्रन्थालयं गत्वा ग्रन्थं पठति ग्रन्थालयः जानन्ति किल ग्रन्थालयः लैब्ररी तत्र गत्वा ग्रन्थं पठति एतदेव वाक्यं तुमुन् उपयुज्य तुमुन् इत्यस्य उपयोगं कृत्वा वाक्यं कथं भवति कपिलः ग्रन्थं पठितुं ग्रन्थालयं गच्छति गौरी सखी गृहं गत्वा पुस्तकम् आनयति
पुस्तकम् आनयति गौरी सखी गृहं सखी means सखी friend. So Gauri goes to her friend's house and brings the pustakam anayati. So you need the tumun of anayati. Kimartham gachati Gauri sakhi gruham pustakam आनेतुं कथं स्मरामि नयति नेतुमिति अत्र पश्यतु पुनः अत्र पृष्ठं पश्यन्तु दट् वर्ब्स् लिस्ट् दट् यु गाट् अत्र नयति इत्यस्ति नयति नयति नेतुं नयति सर्वे पश्यन्ति किल नयति नेतुम् आनयति आनेतुं नयति to carry to take anayati to bring so anetum is the tumun rupam atah vakyam vakyasya parivartanam katham karaniyam gauri pustakam anetum anetum sakhi gruham gachati gauri pustakam anetum Sakhi Gruham Gachati. Gauri goes to her friend's house, to bring a book. Chitrakaraha Chitram Likhitva Dhanam Sampadayati. Dhanam Sampadayati. Chitrakaraha, like an artist. Chitram Likhitva. By he is an artist, by painting or creating an art, he earns his money. Dhanam sampadayati. Sampadayati tumun rupam sampadayati yati asti. So what is the form right now? See in this second page that list of verbs what you have. On the second page, tatra at the bottom, there are like pujayati, preshayati, prakshalayati, yati, sthapayati, suchayati, tarjayati. Tatra tumun rupani pasyantu. Pujayati, tumun rupam, pujayitum. Preshayati, preshayitum. Prakshalayati, prakshalayitum. Ataha, sampadayati, tumun rupam, Sampadayitum. Chitrakaraha Dhanam Sampadayitum Chitram Likhati. Chitram Likhati. Evam. Anyani Bhavantah Swayam Kuruvantu Evam Karaniyam. Kim Karaniyam? Tatra Kim Kartum. Tatra Kimapi कर्ता कार्यं करोति तस्य तुमुन् रूपं भवति एकं बालिका सम्यक् पठित्वा उत्तीर्णा भवति बालिका उत्तीर्णा भवितुं सम्यक् पठति third sentence एवं त्वा तुमुन् अनन्तरं भवन्तः स्वयं so you please complete this exercises on your own.